हिरण्यं विन्दयङ्गामस्वं पुरुषानहो अश्वभोर्वावनमध्यानि हस्तिनाथ प्रबोधिनी श्रियं देवीमुपह्वये श्रीर्मा देवीजुषतां तां सोऽस्मितां हिरण्यप्राकारामाध्वान् ज्वलन्तीं तृप्तां तर्पयन्ति पद्मे स्थितां पद्मवर्णां त्वामिहोपह्वये श्रियं चन्द्रां प्रभासां यशसाज्ज्वलन्तीं वैरोचने कर्मदेवजुष्टामुदारा तां पद्मिनीं शरणमहं प्रपद्ये लक्ष्मीर्मेणस्य तां त्वां ऋणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिर्तपवृक्षोऽधबिल्वः तस्य फलानि तन्तु मायान्तरायाश्च बाह्या अलक्ष्मी उपैतु मां देवसः कीर्तिश्च मणिना सह प्रातिर्भूतोतिराश्रयेऽस्मिन् कीर्तिवृद्धिं ददातु मे क्षुप्तिमासाबलां ज्येष्ठान्दुतमे गृहा गन्धद्वारान् दुरादर्शान् नित्यपुष्टान् करीषिणी